नमस्कारः। भवतां समेषाम् अद्यतनीयकक्षायां गणितस्य एषा कक्षा वर्तते। सुस्वागतं मया अत्र विधीयते। पञ्चमम् इदं पत्रं सूर्यसिद्धान्तः यस्य पूर्वार्धं वर्तते। सूर्यसिद्धान्तः अस्माकं ज्योतिषशास्त्रस्य गणितीयप्रक्रियायाम् आर्षग्रन्थरूपेण विराजते। ग्रन्थेऽस्मिन् गणितीयज्योतिषशास्त्रस्य गणितीयप्रक्रियाणां क्रमबद्धरूपेण समीक्षा कृता वर्तते। अस्य त्रयोदशतमोऽयं पाठः यस्य विषयः इष्टकालिकग्रहसाधनम्। अयि भो छात्राः, अस्य पाठस्य माध्यमेन किं भविष्यति, का उपादेयता अस्य पाठस्य वर्तते, किमर्थम् अस्य पाठस्य अध्ययनं स्यात्, किमर्थम् आचार्यैः अस्य पाठस्य संरचना कृता इत्येतत् सर्वम् इदानीं मया उद्देश्यरूपेण भवतां पुरतः उपस्थाप्यते। पाठस्य अस्य अध्ययनेन छात्राः ग्रहस्पष्टीकरणप्रक्रियायां प्रवृत्ताः भविष्यन्ति। का च सा प्रक्रिया वर्तते, यया प्रक्रियया ग्रहस्पष्टीकरणं समायान्ति, तासां प्रक्रियायां सर्वे छात्राः प्रवीणाः भविष्यन्ति। सहैव भौगोलिकस्थित्यानुरोधेन ग्रहसाधनेपि प्रावीण्यम् आगमिष्यति। यतो हि भौगोलिकस्थित्यानुरोधेन ग्रहसाधनस्य तत्र भिन्न संस्काराणां ग्रहसाधने प्रयोगः क्रियते। अतः कथं तेषां संस्काराणां प्रयोगः कर्तव्यः भौगोलिकाभिप्रायिकत्वेन अत्र छात्राः प्रवीणाः भविष्यन्ति। इष्टकालिकग्रहसाधनस्य गणितीयविधौ अपि छात्राः दक्षाः भविष्यन्ति। कः भवति इष्टकालः, कथं च इष्टकालिकः ग्रहस्य साधनम् अस्माभिः क्रियते इत्यत्रापि तत्र का गणितीयप्रक्रिया वर्तते, गणितीयविधौ अपि छात्राः दक्षाः भविष्यन्ति। ग्रहगणितप्रक्रियासु अपि तत्र दक्षतां प्राप्नुवन्ति छात्राः। तत्र ग्रहगणितप्रक्रिया का वर्तते, कथं सा प्रक्रिया कर्तव्या, तत्र आचार्यैः यानि तत्त्वानि प्रतिपादितानि तानि अत्र मया इदानीं भवतां पुरतः उपस्थाप्यते। अयि भो छात्राः मित्राणि च, एतत्तु सुविदितमेव अस्ति यत् ज्योतिषशास्त्रस्य आद्यप्रयोजनं तु ग्रहस्पष्टीकरणमेव अस्ति। ज्योतिषाम् अर्थात् खगोलीयपिण्डानां ग्रहनक्षत्रतारकाणां गति, स्थिति, स्वरूप, प्रभावादीनाम् अध्ययनं शास्त्रेऽस्मिन् अस्माभिः क्रियते। एतेषु सर्वेष्वपि ग्रहाणां मुख्यत्वञ्च प्रधान्यत्वञ्च आचार्यैः प्रतिपादितं निर्वादरूपेणापि सुप्रतिष्ठितमेव अस्ति। कथितमपि अस्ति अस्माकं वाङ्मये यत् ग्रहैः इदं त्रैलोक्यं सचराचरं व्याप्तं वर्तते। अर्थात् त्रीणि अपि लोकानि सचराचराणि जङ्गमस्थावरात्मकानि ग्रहैः एव व्याप्तानि। ग्रहाधारेणैव सर्वमपि प्रभावितं दृश्यते। ग्रहाणां प्रभावः अस्मिन् भूमौ प्रत्यक्षतः परिदृश्यते। यथा वर्ष, अयन, गोल, ऋतु, युगादि कालविभागानां नियामकः अस्माकं सूर्यः। सूर्योऽयं दिनरात्रयोः निर्धारणमपि रविदर्शनवशादेव जायते। यथोक्तमपि वर्तते, दिनं दिनेशस्य यतोऽत्र दर्शने तमी तमो हन्तुरदर्शने सति। सूर्यस्य वर्षपर्यन्त विभिन्नस्थितिवशादेव विभिन्न ऋतूनां परिवर्तनं परिदृश्यते। यथा रविकिरणाः ऋज्वात्मकाः यत्र पतन्ति तत्रैव ग्रीष्म ऋतुः जायते, तथा च यत्र रवेः तिर्यक्किरणाः पतन्ति तत्र उष्णतायाः अभावात् शीत ऋतु इति भवति। रविकिरण औष्ण्य जनित बाष्पवशादेव मेघाः उद्भवन्ति, तथा च वर्षा ऋतोः आगमनं भवति। भारतीयपरम्परायां सूर्यचन्द्रयोः परस्परसम्बन्धेन जायमानतिथ्यनुसारेण मासगणना जायते। वनस्पतिष्वपि सूर्यचन्द्रमसोः प्रत्यक्षप्रभावः सन्दृश्यते। औषधीनां परिवर्तनमपि चन्द्रप्रभावादेव जायते। अस्मात् कारणात् ऋग्वेदे प्राप्यते यद चन्द्रः औषधीनां पतिः इति। एवमेव प्रभावशास्त्रस्य दृशापि
अन्येषामपि ग्रहाणां प्रभावः समस्त सकलचराचर जीवेषु दृश्यते अनुभूयते च। अतः ज्योतिषशास्त्रे ग्रहाणां महत्त्वं सिद्धमेवास्ति। एवं प्रकारेण तत्र ग्रहगणितसहैव कालगणना अपि अस्य शास्त्रस्य मुख्यकार्यं वर्तते। कालः सृजति भूतानि, कालः संहरते प्रजाः इत्यनुसारेण कालात् बहिः किमपि नास्ति। अर्थात् कालैव अस्याः सृष्टेः प्रादुर्भावः, स्थितिः, लयश्च जायते। अत्र पाठेऽस्मिन् ग्रहकालयोः यः सम्बन्धः तत् प्रदर्शितं विद्यते। वस्तुतः ग्रहाः अपि काले एव अन्तर्निहिताः सन्ति। तथा च ग्रहसञ्चरणमाध्यमेन शास्त्रेऽस्मिन् कालज्ञानं जायते। अतः ज्योतिषशास्त्रे कालग्रहयोः परस्परसम्बन्धः वर्तते एव। विपुलाकारवन्तोऽन्ये गतिमन्तो ग्रहाः किल इति शास्त्रोक्तवचनानुसारेण ग्रहाः नभसि प्रवहवायुना सहैव स्वकीयगत्यापि सततं पूर्वाभिमुखं भ्रमन्ति। एतेषां सर्वेषामपि ग्रहाणां योजनात्मिका या गतिः सा गतिस्तु समाना एव, परञ्च ऊर्ध्वोर्ध्वस्थितिवशात् कलात्मिका या गतिः तस्याः माने अन्तरम् आयाति। वस्तुतः ग्रहाणां गतिः अपि कालानुरोधेन निर्धार्यते। एकस्मिन् सावनदिवसे यो ग्रहः आकाशे स्वकीयकक्षायां यावन्मितः चलति तावन्मितः तद् ग्रहसम्बन्धी गतिः भवति। एषा गतिः भिन्नकारकजन्यवैलक्षण्यात् प्रतिदिनं भिन्ना भिन्ना भवति, परन्तु मध्यमगतिस्तु अनुपातसिद्धत्वात् सर्वदा समाना एव भवति। अनेनैव प्रविधिना ग्रहाणां कालसम्बद्धाः युगीयभगणाः कल्पीयभगणाः वा ग्रन्थकारैः स्वस्वग्रन्थेषु पठिताः। अतः वयं सरलतया गणितीयविधिना अनुपातमाध्यमेन ग्रहाणां मध्यमगतेः आनयनं कथं कर्तव्यं तत् कर्तुं शक्नुमः। ज्योतिषशास्त्रीयमते तत्र सृष्ट्यारम्भादेव ग्रहाणां सञ्चारः कालगणना च प्रारभ्यते। सृष्ट्यारम्भकालविषये मतान्तरं प्राप्यते, यथा लङ्कायाम् अर्धरात्रिकालिकः इति। सूर्यसिद्धान्तमतानुसारेण अर्धरात्रिकालिकः तथा च लङ्कानगर्याम् उदयाच्च भानोः इति भास्कराचार्योक्तप्रमाणवचनात् लङ्कादेशीय सूर्योदयकालिकग्रहः प्राप्यते। इष्टकालिकग्रहसाधनप्रसङ्गे इष्टकालपदमीमांसा अपि अत्यावश्यकी वर्तते। अस्माकं ज्योतिषशास्त्रे इष्टकालपदः अनेकार्थवाचकः। तत्र प्रभावशास्त्रप्रसङ्गे जन्माङ्गनिर्माणप्रक्रियायां जन्मदिवसीय सूर्योदयात् जन्मकालपर्यन्तः यो हि कालविशेषः सः कालः इष्टकालपदवाच्यः। यतो हि ग्रहाः गतिमन्तः भवन्ति, अतः सिद्धान्तज्योतिषपरम्परायां ग्रहस्पष्टीकरणावसरे कालभेदात् स्पष्टग्रहानयने परिवर्तनम् आयाति। अतः सम्पूर्णदिवसस्यापि कालखण्डविशेषाभिप्रायिकः ग्रहः स्पष्टः भवति। सूर्यसिद्धान्तानुसारेण अनुपातसिद्धमध्यमग्रहः यः भवति, अनुपातसिद्धमध्यमग्रहः सः लङ्का अर्धरात्रिकालिकः लभ्यते। अतः अर्धरात्रिकालात् वाञ्छितकालपर्यन्तकालविशेषः अपि इष्टकालपदवाच्यः भवति। अनेन परिज्ञायते यद् वस्तुतः अभीष्टकर्मसम्बन्धिकाल एव इष्टकालो भवति। इष्टकालोपि भिन्नभिन्नकालमापकत्वात् भिन्नभिन्नमापकेषु भवितुं शक्यते, परन्तु अस्य माने किमपि अन्तरं न भवति। यथा होरात्मकम् इष्टकालमानं, घट्यात्मकम् इष्टकालमानं, पलात्मकम् इष्टकालमानं, घण्टात्मकम् इष्टकालमानं, मिनटात्मकं वा इष्टकालमानं भवितुं शक्यते, परञ्च तस्य माने किमप्यन्तरं नास्ति, न भवति। ज्योतिषशास्त्रवाङ्मये सर्वत्र घटिपलादीनामेव प्रयोगः सन्दृश्यते। अतः तदेष्टकालः अपि बाहुल्येन घटिपलादिषु एव भवति। परन्तु ग्रहस्य मानं तु राश्यादिकं भवति।
ग्रहगणना तु नाडीवृत्ते भवति, तथा च ग्रहाणां नियमनं क्रांतिवृत्ताभिप्रायिकं राश्यादिमाने भवति। ग्रहमान कालमान मापकयोः कोटिभेदत्वात् घट्यादिष्टकालेन राश्यादि ग्रहमाने प्रत्यक्ष परिवर्तनं तु न संभाव्यते। अतः तत्र त्रैराशिकानुपात सहाय्येन इष्टकालाभिप्रायिक ग्रह साधनं क्रियते। यदि अस्माकम् इष्टकालः काल एव वर्तते तर्हि मध्यमग्रहे कोऽपि संस्कारस्य तत्र आवश्यकता एव नास्ति, यतोहि शून्य इष्टकालत्वात् मध्यमग्रह एव तात्कालिकः स्यात्। यथा यथा इष्टकालः परिवर्धते तथा तथा ग्रहस्य राश्यादिक मानेपि अंतरम् अभिवर्धते। इष्टकालमानाभिप्रायेण गताग्रिम अर्धरात्रिकालाभ्यामपि तात्कालिक ग्रह साधनं सौकर्यार्थं भवितुं शक्यते। एवं प्रकारेण तत्र वृत्तचित्र माध्यमेन कथं वयं ज्ञातुं शक्नुमः, कथम इष्टग्रह साधनस्य या प्रक्रिया वर्तते सा प्रक्रिया वयं चित्र माध्यमेनापि ज्ञातुं शक्नुमः, तदत्र मया इदानीं भवतां पुरतः उपस्थाप्यते। क इति अस्मिन् चित्रे प्रदर्शितेऽस्मिन् चित्रे क इति उत्तरध्रुवः, ख इति दक्षिणध्रुवः, घ इति पूर्वबिन्दुः, ग च पश्चिमबिन्दुः, क च ख इति याम्योत्तररेखा सा एव मध्यरेखापि वर्तते। ग च घ इति पूर्वापरा रेखा नाडीवृत्तं वा भवति। च इति शून्याक्षांश रेखांश देशः। य र इति ग्रहस्य भ्रमणमार्गः। तच्च स्वरविशिष्ट ल इति मध्यरात्रिकालात् पूर्वं ग्रहस्थितिः। स्वरद्वय विशिष्ट ल इति मध्यरात्रिकालिकः ग्रहः। स्वरत्रय विशिष्ट ल इति मध्यरात्र्युत्तरकालिक ग्रहस्थितिः। पाठेऽस्मिन् स्वरद्वय विशिष्ट स्वरत्रय विशिष्ट ल इति स्थित्यानुरोधेन कालाभिप्रायिक ग्रहानयनं कथं कर्तव्यमिति सविस्तरेण विवेचितम् अस्ति। इष्टकालिक ग्रह साधन प्रसंगे अस्माकं सूर्य सिद्धान्ते यत् सूत्रं प्राप्यते, अर्थात् तेन सूत्रेण संस्कृतः ग्रहः एव इष्टकालिक ग्रहः भवति, तदत्र मया इदानीम् उपस्थाप्यते। तत्रोक्तं वर्तते यद् इष्टनाडी गुणाभुक्तिः षष्ट्या भक्ता कलादिकं गते शोध्यं युक्तं गम्ये कृत्वा तात्कालिको भवेत्। अर्थात् तत्र भुक्तिस्तु सर्वविदिता एव वर्तते। साध्यग्रहस्य कलात्मिका मध्यमा या गतिः सा इष्टनाडी गुणा कर्तव्या। तत्र गतघटिकामानेन गम्यघटिकामानेन वा संगुणिताः। षष्ट्या षष्ठीसंख्यया भक्तानाम विभाज्या। तत्र यल्लब्धिप्राप्य यल्लब्धं वर्तते कलादिकं तद् लिप्तादिकमपि तदेव भवति। फलं गते सति अर्थात् अर्धरात्रिकालात् पूर्वे कालिके इष्टकाले सति आहरगणोत्पन्न मध्यरेखादेशीय अर्धरात्रिकालिक ग्रहात् शोध्यं कर्तव्यम् अर्थात् विरहितं कर्तव्यं। तथा च गम्ये सति अर्धरात्रिकालात् अनन्तरकालिके इष्टकाले सति आहरगणोत्पन्न मध्यरेखादेशीय अर्धरात्रिकालिक ग्रहे युतम् अर्थात् धनं कृत्वा विधाय तात्कालिकः अर्थात् इष्टकालिकः ग्रहः भवति, स एव स्वभिष्टकालिकः। सामान्येन सरलतयापि वयं वक्तुं शक्नुमः यद् मध्यमग्रहस्य मध्यमा गतिः गम्य घटिकाभिः संगुणिता कार्या, पुनश्च षष्टिभिश्च विभक्ता कार्या। यदा सा कलात्मिका लब्धिः संप्राप्यते सा यदिष्टकालः गतः स्यात् तदा मध्यरात्रिकालात् पूर्वकालिकः वर्तते। यदि मध्यग्रहात् तदा तर्हि मध्यग्रहात् विशोध्यः। यदि च इष्टकालः गम्यः स्यात् तदा मध्यरात्रिकालेष्टकालिक वर्तते, तर्हि पूर्वोक्तलब्धि मध्यग्रहे संयोज्य तदा तात्कालिकग्रहमानं समुपलभ्यते। अत्र का उपपत्तिः वर्तते, किमर्थं धनं किमर्थं ऋणं गम्येप एवमेव किमर्थं कृतं, गम्ये
अन्यत् यत्किमपि तत्र उपरि अस्माभिः सूत्रमाध्यमेन प्रदर्शितं तत्र का उपपत्तिः वर्तते, किमर्थं तदेव कृतम् एतदर्थम् आचार्यैः निर्दिष्टं वर्तते। इदं तु सर्वविदितमेव अस्ति यद् मध्यमग्रह अनुपातसिद्धः वर्तते, तथा च सूर्यसिद्धान्तीय मतानुसारेण अनुपातेन आनीत मध्यमग्रहः यः भवति सः तु मध्यरेखादेशीयः अर्धरात्रिकालिकः भवति। यतोहि ग्रहाः गतिमन्तः भवन्ति, अतः मध्यरात्रिकाले यत्र भवन्ति न तत्र मध्यरात्रितः पूर्वं पश्चाच्च स्वस्वगत्यानुरोधेन तेषां राश्यादिमाने परिवर्तनमायाति। शीघ्र गतिमतां ग्रहाणां माने अधिकं परिवर्तनं, तथा च मंदगतिक गतिमतां नाम ग्रहाणाम् अल्पं परिवर्तनं जायते। अतः मध्यरात्रिकालात् प्रागिष्टकालः पश्चाद् वा यदि इष्टकालः स्यात् तर्हि अभीष्टकाले ग्रहस्य मध्यमस्थितिः कुत्र भविष्यति अस्य ज्ञानं प्रथमं मध्यरात्रिकालेष्ट कालयोः अंतरसाधनं कर्तव्यम्। यदि मध्यरात्रिकालात् इष्टकालः प्राक् स्यात् तदा इष्टकालः मध्यरात्रिकालात् विशोधनीयः, तथा च यदि मध्यरात्र्युत्तरकालेष्टकालः कालिकेष्टकालः स्यात् तर्हि इष्टकालात् मध्यरात्रिकालः हीनः कर्तव्यः। इष्टकाले ग्रहस्य मध्यमस्थानावगमनार्थं तत्कालानुरोधेन ग्रहस्य मध्यरात्रिकालीनस्थितौ कियन्मितन् अन्तरम् आगमिष्यति इत्यस्य ज्ञानम् अपेक्षितं भवति। अस्य ज्ञानं तु त्रैयाशिकानुपातेन सरलतयापि कर्तुं शक्नुमः वयम्। एकस्मिन् दिवसे षष्टिघटिकाः भवन्ति, तथा च ग्रहाणां पठित मध्यमा गतिरपि एकदिवसीया एव भवति। कालमानं घट्टिकात्मकं गतेः मानं च कलात्मकं वर्तते। अतः अनुपातः क्रियते यत् यदि षष्टिघटिकाभिः ग्रहगतिकलाः समुपलभ्यन्ते तर्हि आभिः गताभिः वा गम्याभिः पूर्वापरेष्टघटिभिः किमिति त्रैराशिक साहाय्येन गतगम्येष्टकाल संबंधितं चालनम् आनीतव्यम्। यदि गतेष्टघटिकाः सन्ति तदा अनेन चालनेन अहर्गणोत्पन्न ग्रहः विरहितः कर्तव्यः, तथा च यदि गम्येष्टकालः वर्तते तदा अहर्गणोत्पन्न ग्रहे चालनमिदं योजनीयं धनं कर्तव्यं। तदा अस्माकं स्वाभीष्टकालिकः मध्यमग्रहः समुपलभ्यते। सर्वम् इदम् आनीतम् अस्माकम् इदानीम् अस्माभिः अनुपातेन प्रदर्श्यते। तत्र षष्टिघटिकाः अनुपात इष्टघटिकाः समानुपात दैनिकी गतिः अनुपातश्च इष्टघटिकाभिप्रायिकगतिः। अतः तत्र इष्टघटिकाभिप्रायिकगतिः तत्र इष्टघटिकाः गुणित दैनिकगतिः तत्र यल्लब्धं तच्च षष्टिघटिकाभिः विभज्य यदि गतेष्टकालः तर्हि इष्टकालिकग्रहस्थितिः का भविष्यति तर्हि मध्यरात्रिकालिकः यः ग्रहः ततः ऋणं कर्तव्यं। किं कर्तव्यं? तत्र ऋणं कर्तव्यम्। इष्टघटिकाः गुणित दैनिकगतिः षष्टिभिः विभज्य तत्र मध्यरात्रिकालिकग्रहे ऋणं कर्तव्यम्। यदि च गम्येष्टकालः स्यात् तर्हि इष्टकालिकग्रहस्थितिः का भविष्यति तर्हि मध्यरात्रिकालिकः यः ग्रहः तत्र धनं कर्तव्यं। तत्र इष्टकालिकाः गुणित दैनिकगतिः षष्टिभिः विभज्य मध्यरात्रिकाले ग्रहे योज्य तत्र अस्माकम् अभीष्टकालिकः ग्रहः जायते। एवं विधस्थित्यां मध्यरात्रिकालाद् यदि इष्टकालः प्रागवस्थितः भवति तर्हि तस्य विशोधनं जायते। अतः गतेष्टकालाद् प्राग ऋणात्मकस्य यत् चिह्नं भवति तत् स्थापनीयं। तथा च यदि इष्टकालः मध्यरात्रिकालात् पश्चाद्वर्ती भवति तदा धनात्मकस्य यत् चिह्नं भवति तत् स्थापनीयम्। मार्गगतिकग्रहाणाम् इष्टकालिकसाधनम् अनेन विधिना क्रियते सुगमतया, परन्तु क्रांतिमण्डलग्रहविमण्डलयोः सम्पातरूपस्य पातस्य गतिस्तु विपरीतदिशि भवति। अतः प्रागुक्तविधिना पातसाधनं न भवितुं शक्यते। पातेष्वपि प्रमुखतया राहो संज्ञया प्रसिद्धस्य चंद्रपातस्य एव प्रयोजनत्वात् साधनम् अत्र क्रियते। राहोः अपि इष्टकालिक मानसाधनार्थं चालनसाधनं यावत् विधिस्तु समाना एव, परञ्च साधितचालनस्य
आहरगुणोत्पन्न मध्यरात्रिकालिकमाने विपरीतसंस्कारः कर्तव्यः। अर्थात मध्यमग्रहे यदा चालनं योजितं तस्यां स्थित्यां मध्यमराहोः चालनं विशोधनीयं, तदा च यदा चालनं विशोधितं तस्यां स्थितायां मध्यमराहोः चालनं विशोधनीयमिति। तत् समीकरणमाध्यमेनापि इदानीं भवतां पुरतः मया उपस्थाप्यते। तत्र पातस्य का स्थितिः तत्र भविष्यति। यदि इष्टकालः यदि गतः स्यात् तर्हि इष्टकालिकपातस्थितिः, तत्र मध्यरात्रिकालिकपातः यः भवति तत्र युतं कर्तव्यं। किम्? इष्टघटिकाः गुणित दैनिकगतिः यल्लब्धं तद् षष्टिघटिकाभिः विभज्य मध्यरात्रिकालिकपाते धनं कृत्वा पातसिद्धिर्भवति। यदि च गम्यष्टकालः भवेत् तर्हि इष्टकालिकपातस्थितिः तत्र षष्टि इष्टघटिकाः गुणित दैनिकगतिः षष्टिघटिकाभिः विभज्य मध्यरात्रिकालिकपाते तत्र ऋणं कर्तव्यम्। इष्टकालिकानुपात सिद्धपात ग्रह साधनावसरे अयं विपरीतसंस्कारः पातेषु एव क्रियते, न कदापि ग्रहेषु। तदैव शंका जायते यत् किमर्थं विपरीतसंस्कारोऽयं पातेष्वेव क्रियते न तु ग्रहेषु। ग्रहाः अपि वक्रगत्या विपरीतदिशि गच्छन्तः दृश्यन्ते, अतः विपरीतसंस्कारः तेष्वपि भवितुं शक्यते। अत्र ध्यातव्यः पक्षोऽयं वर्तते यद् विपरीतदिशि वक्रगत्या गच्छन्तः यो ग्रहः नभसि दृश्यते सः तु स्पष्टग्रहः भवति, न तु अनुपातसिद्धमध्यमः ग्रहः। मध्यमग्रहस्य साधनं तु त्रैराशिकानुपातेन क्रियते, अतः अनुपातलब्धत्वात् मध्यमः ग्रहः कदापि वक्रगतिकः न भवितुं शक्यते। अतः विपरीतसंस्कारः पातेष्वेव कर्तव्यः। अयि भो छात्राः मित्राणि च, इष्टकालिकग्रहसाधनं कथं कर्तव्यं प्रसङ्गेऽस्मिन् गतेरपि महत्त्वपूर्णं स्थानं विद्यते। गत्याभिप्रायेण मध्यरात्रिकालिकः यः ग्रहः इष्टकालिकः जायते, यतोहि अत्र मध्यमग्रहः स्वीकृतः, अतः गतिरपि मध्यमा एव भवति। मध्यमगतिमानसाधनार्थं सामान्यानुपातः वर्तते यदि कल्पकूदिनैः युगकूदिनैः वा ग्रहस्य कल्पीयभगणाः युगीयभगणाः वा समुपलभ्यन्ते तदा दिने किमिति तत्र लब्धि ग्रहस्य मध्यमा गतिः भवति। अनेन प्रकारेण ग्रहाणां मध्यमा गतिः साधनीया। अत्र प्रसङ्गवशात् सूर्यसिद्धान्तमतानुसारेण ग्रहाणां मध्यमा गतिः कथं साध्यते तदत्र उपस्थाप्यते। यथा अस्माभिः पूर्वमेव पठितं वर्तते यत् सूर्यस्य युगीयभगणाः भवन्ति 4 3 2 0 0 0 0 इति। ततश्च युगकूदनानि 1 5 7 7 9 1 7 8 2 8। एवं मध्यमा या गतिः रवेः वर्तते तस्य आनयनेन उपरोक्तसूत्रेण कृते सति तत्र 5 नवकलाः 8 विकलाः इति सूर्यस्य मध्यमा गतिः सिद्ध्यति। चन्द्रस्य युगीयभगणाः पठिता एव, युगीयकूदिनान्यपि पठिता एव। तदा चन्द्रस्य मध्यमा गतिः पूर्वोक्तसूत्रप्रकारेण यदि अनुपातः क्रियते तर्हि 7 9 0 कलात्मका 3 4 इति विकलात्मका इति चन्द्रस्य गतिर्भवति। शुक्रस्य अपि एवं प्रकारेण त्रैराशिकानुपातेन तत्र युगीयभगणाः पठिताः, युगीयदिनान्यपि पठितानि। शुक्रमध्यमगति अनेन कृते सति सूर्यसमाना एव जायते, यतोहि तत्र युगीयभगणाः सूर्यसमाना एव युगीय, अतः तत्र तयोर्मध्ये मध्यमागतिः समाना एव जायते। शनिस्तु तत्र शनेः युगीयभगणाः 1 4 6 5 6 8 इति भवति, अतः मध्यमगतिः मन्दस्य भवति कलाद्वयमिति। चन्द्रपातस्य राहोः यथा तत्र अस्माभिः पूर्वमेव उक्तं वर्तते यत् तत्र पाते विपरीतसंस्कारः कर्तव्यः, अतः तत्र राहोः युगीयभगणाः 2 3 2 3 3 8 इति युगीयकूदिनानि। अतः तत्र राहोः मध्यमगतिः 3 कला 11 विकलाः इति भवति। अनेन
ज्ञायते यत् सारणिमाध्यमेनापि प्रदर्शितं वर्तते यत् सूर्यस्य या मध्यमा गतिः अनुपातसिद्धः वर्तते, चन्द्रस्यापि बुधस्य कुजस्य गुरोः चत्वारि कला एकोनषष्टि विकलाः इति मध्यमा गतिः भवति। अन्येषां ग्रहाणां तु अस्माभिः सर्वेषाम् अत्र मध्यमा गतिः साधिता एव वर्तते। अहर्गण साधितः ग्रहः रेखादेशीय अर्धरात्रिकालिकः भवति, न तु स्वदेशीयार्धरात्रिकालिकः। यदि रेखादेश एव स्वदेशः स्यात् तर्हि अन्तरं न जायते, परन्तु यदि तयोर्मध्ये अन्तरं वर्तते तदा देशान्तरसंस्कारेण संस्कृतः मध्यमग्रहः स्वदेशीय मध्यरात्रिकालिकः जायते। एतदर्थम् अनुपातः क्रियते यत् यदि योजनात्मक स्फुटभूपरिधौ ग्रहगतिकलाः प्राप्यन्ते तर्हि देशान्तरयोजनेषु किमिति तत्र लब्धि देशान्तराभिप्रायिक कलात्मकम् अन्तरं भवति। यदि मध्यरेखातः स्वदेशः प्राग्दिशि भवति तर्हि मध्यमग्रहात् कलात्मकमानमिदं विशोधनीयं। यदि च स्वदेशात् मध्यरेखातः स्वदेशः पश्चिम दिशि स्यात् तदा इदं कलात्मकं मानं ग्रहे योजनीयम्। एवं प्रकारेण ग्रहः स्वदेशीय अर्धरात्रिकालिकः जायते। तदनन्तरं स्थानीय मध्यरात्रिकालाद् अपि स्थानीयकालाभिप्रायिक इष्टकालिकग्रहस्य साधनं कर्तुं शक्यते। एतदर्थं पूर्वोक्त प्रकारानुसारेण एवं स्थानीय मध्यरात्रिकालाद् स्थानीय इष्टकालपर्यन्त कालखण्डं प्रसाद्य तदभिप्रायिक चालनस्य फलं विज्ञाय तदफलं मार्गगतिकग्रहेषु विलोमगतिकपातेषु च पूर्वोक्त प्रकारेण कर्तव्यम्। अत्र उदाहरणमाध्यमेनापि प्रदत्तमस्ति। अहर्गुणोत्पन्नमध्यमः सूर्यः सप्तराशि 15 अंशाः 25 कला 30 विकलाः इति सूर्यस्य मध्यमा गतिः उपरोक्ता एव वर्तते। इष्टकालः चेत् कल्पितः वर्तते 10 घटिकाः। एवं तच्च गत इति पूर्ववर्णित प्रकारानुसारेण चालनफलं 10 गुणित मध्यमा गति षष्टिभिर्विभज्य, अतः तत्र यद् मानं लभ्यते तत्तु नवकला 51 विकला 20 प्रतिविकलाः स्वल्पान्तरत्वात् नवकला 51 विकला इति अनुमन्यते। यतो हि इष्टकालः गतः अत मध्यमग्रहे शोधनेन तत्र इष्टकालिक मध्यमसूर्यः जायते। सप्तराशि 15 अंशाः 15 कलाः 39 विकलाः इति। एवं प्रकारेण तत्र अग्रेपि बहूनि उदाहरणानि सन्ति। तत्र यथा अहर्गुणोत्पन्नराहुः तत्र पातस्य इदानीं चर्चा क्रियते। तर्हि पंचराशि 10 अंशाः 11 कलाः 12 विकलाः चेद इति राहुपातस्य मानं वर्तते। तर्हि राहोः गतिः तु उपरोक्ता एव अस्ति। 3 कला 11 विकलाः। इष्टकालोपि 30 घटिका गम्यः चेत् क्रियते तर्हि पूर्वोक्त प्रकारानुसारेण चालनफलं तत्र यः अनुपातः क्रियते अनेन तत्र एककला 36 विकला स्वल्पान्तरात्वात् ज्ञायते। यद्यपि इष्टकालः गम्यः परन्तु पातस्य विलोमगतित्वात् मध्यममानात् विशोधनेन मानं प्राप्यते। पंचराशि 10 अंशाः 9 कलाः 36 विकलाः इति। तदेव इष्टकालिक चन्द्रपातः। अयि भो छात्राः, अस्माभिः अस्य पाठस्य अध्ययनं कृतं। तत्र अस्माभिः किं अस्माभिः पठितम् एतत् सर्वम् इदानीं तत्र का चर्चा अस्माभिः कृता अत्र वयं तद् उपस्थापयामः मनसि निधाय। अत्र सूर्यसिद्धान्तीयमतेन अनुपातलब्धः मध्यमग्रहः यः भवति सः लङ्कादेशीय मध्यरात्रिकालिकः भवति। मध्यरात्रिकालात् अभीष्टकालपर्यन्त कालविशेषः एव इष्टपदेन सूच्यते। ग्रहस्य या मध्यमा गतिः सा स्वेष्टगतगम्यनाडिकाभिः संगुणिता तथा षष्टिभिश्च विभाजितव्या। यत् कलात्मकं मानं तदेव चालनं फलं भवति। यदि इष्टकालः मध्यनिशीथकालात् पूर्वकालिकः भवति तदा चालनफलं मध्यमग्रहात् विशोधनीयं। तथा च यदि
इष्टकालः मध्यरात्रिकालाद् इष्टकालिकः भवति तर्हि चालनफलं मध्यग्रहे संयोजयेत्। एवं प्रकारेण तात्कालिकग्रहमानं प्राप्यते। ग्रहपातानां विपरीतदिशि भ्रमणत्वात् ग्रह मध्यमग्रहे चालनफलस्य संस्कारः वैपरीत्येन क्रियते। अर्थात् यदि इष्टकालः गतः स्यात् तदा चालनफलं मध्यमग्रहे योजनीयं, तथा च यदि इष्टकालः गम्यः वर्तते तर्हि चालनफलं मध्यमग्रहात् विशोधयेत्। एवं प्रकारेण तत्र मध्यमग्रहस्य साधनं त्रैराशिकानुपातेन क्रियते। अनुपातेन सिद्धत्वात् मध्यमः यः ग्रहः सः सदैव मार्गगतिकः भवति। अस्य पाठस्य अस्माभिः चर्चा कृता, यत् किमपि अस्माभिः बहु किमपि अनेन पाठमाध्यमेन अधीतम् इत्येव उक्त्वा अहं विरमामि। नमस्कारः।